ॐ श्री अनन्तानन्तरूपाय नमः। ॐ श्री अक्रूराय नमः। ॐ श्री अपमृत्युविनाशाय नमः। ॐ श्री उज्ज्वलाय नमः। ॐ श्री आत्मज्योतिषे नमः। ॐ श्री अरण्यतत्त्वरूपाय नमः। ॐ श्री कुष्माण्डगणनाथाय नमः। ॐ श्री अतीन्द्रियाय नमः। ॐ श्री केशिसहायकाय नमः। ॐ श्री कालवक्राय नमः। ॐ श्री कच्छपाय नमः। ॐ श्री कामेश्वराय नमः। ॐ श्री ज्ञानात्मकाय नमः। ॐ श्री उग्रकूर्मरताय नमः। ॐ श्री गुणाकेशाय नमः। ॐ श्री सुदर्शनाय नमः। ॐ श्री देवदेवेशाय नमः। ॐ श्री मधुसूदनाय नमः। ॐ श्री करुणासिन्धवे नमः। ॐ श्री सप्तविंशतिकात्मने नमः। ॐ श्री विश्वात्मकाय नमः। ॐ श्री वागीश्वराय नमः। ॐ श्री यज्ञवाराहाय नमः। ॐ श्री स्वर्गापवर्गदात्रे नमः। ॐ श्री चतुर्वेदमयाय नमः। ॐ श्री शालिग्रामनिवासाय नमः। ॐ श्री नीलवस्त्रधराय नमः। ॐ श्री जलवासाय नमः। ॐ श्री ज्वालामालास्त्रुपाय नमः। ॐ श्री जराजन्मादिदूराय नमः। ॐ श्री जाह्नवीजनकाय नमः। ॐ श्री गरुडध्वजाय नमः। ॐ श्री अमरप्रियाय नमः। ॐ श्री त्रिकालज्ञानरूपाय नमः। ॐ श्री करुणाकराय नमः। ॐ श्री वृषभध्वजाय नमः। ॐ श्री पिशाचग्रहधातिने नमः। ॐ श्री तत्पुरुषाय नमः। ॐ श्री त्रिमूर्तिविधाये नमः। ॐ श्री दीप्तरूपाय नमः। ॐ श्री धर्मार्थकाममोक्षाय नमः। ॐ श्री बुद्धिप्रदाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री धर्मनेत्राय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री निर्गुणाय नमः। ॐ श्री निर्मलाय नमः। ॐ श्री निर्मोहाय नमः। ॐ श्री नारायण पूर्णसिद्धाय नमः। ॐ श्री सत्यासत्यरूपिणे नमः। ॐ सप्तलोकानन्तरस्थाय नमः। ॐ श्री स्वच्छरूपाय नमः। ॐ। श्रीशुचीश्वराय नमः। ॐ श्रीमृत्युञ्जयाय नमः। ॐ श्रीमेघश्यामाय नमः। ॐ श्रीमधुकैटभहन्त्रे नमः। ॐ श्रीमहाविष्णवे नमः। ॐ श्रीमत्स्वरूपाय नमः। ॐ श्रीशङ्खचक्रगदापद्मधराय नमः। ॐ श्रीरत्नमालाविभूषाय नमः। ॐ श्रीहिरण्यवर्णदेहाय नमः। ॐ श्रीदानवनान्तकाय नमः। ॐ श्रीलोकनायकाय नमः। ॐ श्रीपद्मेशाय नमः। ॐ श्रीपुष्कराक्षाय नमः। ॐ श्रीपुराणपुरुषाय नमः। ॐ श्रीप्रह्लादवरप्रदाय नमः। ॐ श्रीप्रत्यक्षवरदाय नमः। ॐ श्रीपवित्राय नमः। ॐ श्रीपावनाय नमः। ॐ श्रीप्रसन्नाय नमः। ॐ श्रीपापहारिणे नमः। ॐ श्रीपुण्याय नमः। ॐ श्रीपुष्टिकराय नमः। ॐ श्रीप्रधानपुरुषाय नमः। ॐ श्रीपद्मे नेत्राय नमः। ॐ श्रीबहुयोजन विस्तीर्णाय नमः। ॐ श्रीवैकुण्ठाय नमः। ॐ श्रीसच्चिदानन्दविग्रहाय नमः। ॐ श्रीदुःखहराय नमः। ॐ श्रीसर्वारिष्टविनाशाय नमः। ॐ श्रीसर्वसौभाग्यदायिने नमः। ॐ श्रीसर्वशक्तिधराय नमः। ॐ श्रीसर्वरोगाय हारिणे नमः। ॐ श्रीसर्व ऐश्वर्यविधायिने नमः। ॐ श्रीशब्दब्रह्मस्वरूपाय नमः। ॐ श्रीलावण्याय नमः। ॐ श्रीऋग्यजुषामगाय नमः। ॐ श्रीलोकाध्यक्षाय नमः। ॐ श्रीविघ्नकोटिहराय नमः। ॐ श्रीविपक्षयमूर्तये नमः। ॐ श्रीवासुदेवाय नमः। ॐ श्रीवरदाय नमः। ॐ श्रीवरेण्याय नमः। ॐ श्रीवरिष्ठाय नमः। ॐ श्रीविश्वक्सेनाय नमः। ॐ श्रीविरूपाक्षाय नमः। ॐ श्रीविश्वम्भराय नमः। ॐ श्रीश्रीनिवासाय नमः। ॐ श्रीविश्वयोनये नमः। ॐ श्रीसत्यनारायणाय नमः। ॐ श्रीसत्यध्वजाय नमः। ॐ श्रीशुक्तिकर्णाय नमः। ॐ श्रीशतरूपाय नमः। ॐ श्रीसहस्रवदनाय नमः। ॐ श्रीसहस्रायुधधारिणे नमः। ॐ श्रीसुमित्रवरुणाय नमः। ॐ श्री अनन्तानन्तरूपाय नमः। ॐ श्री अक्रूराय नमः। ॐ श्री अपमृत्युविनाशाय नमः। ॐ श्री उज्ज्वलाय नमः। ॐ श्री आत्मज्योतिषे नमः। ॐ श्री अरण्यतत्त्वरूपाय नमः। ॐ श्री कुष्माण्डगणनाथाय नमः। ॐ श्री अतीन्द्रियाय नमः। ॐ श्री केशिसहायकाय नमः। ॐ श्री कालवक्राय नमः। ॐ श्री कच्छपाय नमः। ॐ श्री कामेश्वराय नमः। ॐ श्री ज्ञानात्मकाय नमः। ॐ श्री उग्रकूर्मरताय नमः। ॐ श्री गुणाकेशाय नमः। ॐ श्री सुदर्शनाय नमः। ॐ श्री देवदेवेशाय नमः। ॐ श्री मधुसूदनाय नमः। ॐ श्री करुणासिन्धवे नमः। ॐ श्री सप्तविंशतिकात्मने नमः। ॐ श्री विश्वात्मकाय नमः। ॐ श्री वागीश्वराय नमः। ॐ श्री यज्ञवाराहाय नमः। ॐ श्री स्वर्गापवर्गदात्रे नमः। ॐ श्री चतुर्वेदमयाय नमः। ॐ श्री शालिग्रामनिवासाय नमः। ॐ श्री नीलवस्त्रधराय नमः। ॐ श्री जलवासाय नमः। ॐ श्री ज्वालामालास्त्रुपाय नमः। ॐ श्री जराजन्मादिदूराय नमः। ॐ श्री जाह्नवीजनकाय नमः। ॐ श्री गरुडध्वजाय नमः। ॐ श्री अमरप्रियाय नमः। ॐ श्री त्रिकालज्ञानरूपाय नमः। ॐ श्री करुणाकराय नमः। ॐ श्री वृषभध्वजाय नमः। ॐ श्री पिशाचग्रहधातिने नमः। ॐ श्री तत्पुरुषाय नमः। ॐ श्री त्रिमूर्तिविधाये नमः। ॐ श्री दीप्तरूपाय नमः। ॐ श्री धर्मार्थकाममोक्षाय नमः। ॐ श्री बुद्धिप्रदाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री धर्मनेत्राय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री निर्गुणाय नमः। ॐ श्री निर्मलाय नमः। ॐ श्री निर्मोहाय नमः। ॐ श्री नारायण पूर्णसिद्धाय नमः। ॐ श्री सत्यासत्यरूपिणे नमः। ॐ सप्तलोकानन्तरस्थाय नमः। ॐ श्री स्वच्छरूपाय नमः। ॐ श्री शुचीश्वराय नमः। ॐ श्री मृत्युन्याय नमः। ॐ श्री मृत्युन्यजाय नमः। ॐ श्री मेघश्यामाय नमः। ॐ श्रीमधुकैटभहन्त्रे नमः। ॐ श्रीमहाविष्णवे नमः। ॐ श्रीमत्स्वरूपाय नमः। ॐ श्रीशङ्खचक्रगदापद्मधराय नमः। ॐ श्रीरत्नमालाविभूषाय नमः। ॐ श्रीहिरण्यवर्णदेहाय नमः। ॐ श्रीदानवनान्तकाय नमः। ॐ श्रीलोकनायकाय नमः। ॐ श्रीपद्मेशाय नमः। ॐ श्रीपुष्कराक्षाय नमः। ॐ श्रीपुराणपुरुषाय नमः। ॐ श्रीप्रह्लादवरप्रदाय नमः। ॐ श्रीप्रत्यक्षवरदाय नमः। ॐ श्रीपवित्राय नमः। ॐ श्रीपावनाय नमः। ॐ श्रीप्रसन्नाय नमः। ॐ श्रीपापहारिणे नमः। ॐ श्रीपुण्याय नमः। ॐ श्रीपुष्टिकराय नमः। ॐ श्रीप्रधानपुरुषाय नमः। ॐ श्रीपद्मे नेत्राय नमः। ॐ श्रीबहुयोजन विस्तीर्णाय नमः। ॐ श्रीवैकुण्ठाय नमः। ॐ श्रीसच्चिदानन्दविग्रहाय नमः। ॐ श्रीदुःखहराय नमः। ॐ श्रीसर्वारिष्टविनाशाय नमः। ॐ श्रीसर्वसौभाग्यदायिने नमः। ॐ श्रीसर्वशक्तिधराय नमः। ॐ श्रीसर्वरोगाय हारिणे नमः। ॐ श्रीसर्व ऐश्वर्यविधायिने नमः। ॐ श्रीशब्दब्रह्मस्वरूपाय नमः। ॐ श्रीलावण्याय नमः। ॐ श्रीऋग्यजुषामगाय नमः। ॐ श्रीलोकाध्यक्षाय नमः। ॐ श्रीविघ्नकोटिहराय नमः। ॐ श्रीविपक्षयमूर्तये नमः। ॐ श्रीवासुदेवाय नमः। ॐ श्रीवरदाय नमः। ॐ श्रीवरेण्याय नमः। ॐ श्रीवरिष्ठाय नमः। ॐ श्रीविश्वक्सेनाय नमः। ॐ श्रीविरूपाक्षाय नमः। ॐ श्रीविश्वम्भराय नमः। ॐ श्रीश्रीनिवासाय नमः। ॐ श्रीविश्वयोनये नमः। ॐ श्रीसत्यनारायणाय नमः। ॐ श्रीसत्यध्वजाय नमः। ॐ श्रीशुक्तिकर्णाय नमः। ॐ श्रीशतरूपाय नमः। ॐ श्रीसहस्रवदनाय नमः। ॐ श्रीसहस्रायुधधारिणे नमः। ॐ श्रीसुमित्रवरुणाय नमः।